प्रिय भक्तों, आज हम आपको प्रभु श्री शनिदेव महाराज का एक ऐसा चमत्कारी मंत्र सुनाने वाले हैं। अगर आप इस दिव्य चमत्कारी मंत्र को शनिवार के दिन या शनिवार के अलावा किसी भी दिन ज़िंदगी में एक बार भी सुनकर छोड़ देते हैं तो आपको आपकी संतान कभी भी दुख नहीं देगी और आप जैसा कहेंगे वैसा ही करेगी। आपको कभी भी किसी भी प्रकार की संकट दुविधा में नहीं डालेगी। अगर आप शनिदेव महाराज के इस चमत्कारी मंत्र को 108 बार भी श्रवण कर लेते हैं तो आप पर शनिदेव महाराज की असीम कृपा बरसेगी। वैसे तो जो भी भक्त व्यक्ति इस मंत्र को 108 बार श्रवण या उच्चारण कर लेता है तो उसको कई प्रकार के लाभ प्राप्त होते हैं, साथ ही शनिदेव महाराज का आशीर्वाद भी प्राप्त होता है, जिससे आपकी संतान को सद्बुद्धि प्रदान होती है। इस मंत्र के 108 बार श्रवण करने से आपको शनिदेव महाराज का आशीर्वाद मिलना तय होता है और साथ ही शत्रु बाधा, नकारात्मक शक्तियाँ और असाध्य रोगों से भी मुक्ति मिलती है। साथ ही बल, ध्यान, संतान से सुख और विद्या प्राप्ति का आशीर्वाद मिलता है। बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फ़ोन पर चलाकर 108 बार पूरा श्रवण करना है। वीडियो पसंद आए तो वीडियो को दिल से लाइक करिएगा, हमारे चैनल को सब्सक्राइब करिएगा और कमेंट में जय शनिदेव अवश्य लिखें। तो प्रिय भक्तों, मंत्र कुछ इस प्रकार है। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। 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 ॐ ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। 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 ॐ ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। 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 ॐ। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ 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 नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्।